तन्नो विश्वे उपशन्वन्तु देवाः मदशाढा अभिनयन्तु यज्ञम् तन्नक्षत्रम् प्रसदाम् पशुभ्यः कृषिर्वृष्टिर्यजमानाय कल्पताम् शुभ्राः कन्यायुवतयस्तुपेशसः कर्मकृतः सुकृतो वीर्यावतीः विश्वान् देवान् हविषावर्धयन्तेः अषाढाः काममुपयान्तु यज्ञम् विश्वेभ्यो देवेभ्य स्वाहा षाढाभ्य स्वाहा अनपजय्याय स्वाहा जित्यै स्वाहा उत्तराषाढा नक्षत्रदेवतायै विश्वेभ्यो देवेभ्यो नमः। हर शंकर जय जय शंकर हर हर शंकर जय जय शंकर जय जय शंकर।